अन्ताराष्ट्रीय स्तरे पाकिस्तानं पुनरेकवारं परास्तं। संयुक्तराष्ट्रसुरक्षापरिषदा द्वौ भारतीयौ प्रतिबन्धितसूच्यां स्थापनाय इस्लामाबाद प्रशासनस्य प्रस्तावो न्यक्कृतः। परिषदः 5 सदस्यैः अमेरिका, ब्रिटेन, फ्रांस, जर्मनी, बेल्जियम चेति राष्ट्रैः प्रस्तावोऽवरुद्धः। केन्द्रप्रशासनेन पब्जी इत्येतत् समेत्य 8,100 प्रतिबन्धितानि। प्रशासनेन एतानि भारतस्य सम्प्रभुतायै, अखण्डतायै, सुरक्षायै, शान्तिव्यवस्थायै च हानिकारकाणि प्रतिपादितानि। संसदीय कार्यमन्त्रिणा प्रह्लादजोशिना प्रोक्तं संसदः प्रावृट्सत्रम् आलक्ष्य प्रशासनेन सर्वैः विपक्षिदलैः साकं समनुष्ठितः संवादः। तृणमूलकाङ्ग्रेसदलस्य डेरेक ओ ब्रायन इत्येनम् अतिरिच्य सर्वैः स्वीकृतिः प्रदत्ता। सर्वेषु विषयेषु चर्चाम् ईहते प्रशासनम्। आगामी 7 दिनाङ्कादारभ्य चरणबद्धरीत्या प्रारभ्यते मेट्रो रेल सेवा। केन्द्रीय मन्त्री हरदीप सिंह पुरी मेट्रो सेवा सम्बद्धाम् अधिसूचनां प्राख्यापयत्। सुरक्षादृशा सर्वेभ्यो यात्रिभ्यः कार्मिकेभ्यश्च आवश्यकं भविष्यति मुखावरणं। लक्षणरहितेभ्यः यात्रानुमतिः। देशे कोरोना इति वैश्विकसङ्क्रमणं विरुध्य संघर्षो विवर्धतेतरां। स्वास्थ्यलाभे प्रतिशतं 77 परिमितो परिष्कारः। साम्प्रतं यावत् 29 लक्षाधिकाः जनाः स्वस्थीभूताः। मृत्युप्रकरणेष्वपि अपचितिः। अशेषैः विश्वे च सार्धं 2 लक्षाधिकाः जनाः सङ्क्रान्ताः। अपि च क्रीडावार्तासु अमेरिकीय मुक्तस्पर्धामालिकायाः द्वितीयचक्रे अद्य भारतस्य सुमित नागलः विश्वस्य तृतीयमानाङ्कधारकं डोमिनिक थीम इत्येनं सम्मुखीकरिष्यति। पुरुषवर्गे प्रथमाङ्कधारकः सर्बियादेशीय नोवाक जोकोविच इत्यसौ तृतीयचक्रं प्राविशत्। अभिवादये, अहमस्मि सुरेश चन्द्र शर्मा। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। अन्ताराष्ट्रीयस्तरे पाकिस्तानं पुनरेकवारं परास्तं। संयुक्तराष्ट्रसुरक्षापरिषदा द्वौ भारतीयौ प्रतिबन्धितसूच्यां स्थापनाय इस्लामाबाद प्रशासनस्य प्रस्तावो न्यक्कृतः। परिषदः 5 सदस्यैः अमेरिका, ब्रिटेन, फ्रांस, जर्मनी, बेल्जियम चेति राष्ट्रैः पाकिस्तानीयो अयं प्रस्तावोऽवरुद्धः। संयुक्त राष्ट्र सुरक्षा परिषदि भारतीय प्रतिनिधि टी.एस. त्रिमूर्तिः समसूचयत् यत् आतङ्कवादमालक्ष्य पाकिस्तानीयः तेन तद्देशेभ्यः आभारः प्रकटितः यैः दृढता प्रस्तावो अयं न्यक्कृतः। भारतीय प्रशासनेन महत्वपूर्ण निर्णयं स्वीकृता। पब्जी इत्येतत् समेत्य 8,000 चरिष्णुतन्त्राणि सन्ति प्रतिबन्धितानि। इतः प्रागपि कतिचन चरिष्णुतन्त्राणि प्रशासनेन प्रतिबन्धितानि आसन्। बालकेषु दुष्प्रभावोत्पादकेषु पब्जी इति दूरवाणीपरं चरिष्णुतन्त्रं वर्तते अन्यतमम्। अनेन हि समाजे हत्यासदृशः जघन्यापराधश्च वरिवर्धितः। अवधेयास्पदं वर्तते यत् पब्जी इत्येतत् पिधातुं नैकाभिः संस्थाभिः प्रशासनम् अभियाचितमासीत्। केन्द्रप्रशासनेन राष्ट्रियसुरक्षादृशा सामाजिकहितं च निध्याय एतानि चरिष्णुतन्त्राणि प्रतिबन्धितानि कृतानि। पब्जी इत्येतत् अतिरिच्य प्रतिबन्धचरिष्णुतन्त्रेषु लिविक, वीचेट वर्क, वीचेट रीडिंग, एप लोक इत्येतानि वर्तन्ते अन्यतमानि। संसदः आगामी प्रावृट् सत्रमालक्ष्य संसदीय कार्यमन्त्रिणा प्रह्लाद जोशी वर्येण स्पष्टीकृतं यत् संसदः आगामी सत्रविषये सामाजिकसञ्चारतन्त्रेषु च भ्रामकोत्पादकाः विषयाः विपक्षिनेतृभिः प्रतिपादिताः सन्ति। वस्तुस्थितिः वर्तते यत् यतोहि कोरोना विषाणुतः उत्पन्नासु असाधारणपरिस्थितिषु समायोज्यमाणे संसदीयसत्रे विषयत्रयमधिकृत्य यो विवादः प्रकटितः तत्सम्बन्धे विपक्षिदलैः चर्चा विहिता। सर्वदलीयैः नेतृभिः
अधिकारिभिः एतत् विषयेषु सहमति प्रदत्ता यत् सत्रेऽस्मिन् प्रश्नकालो नैव भविष्यति, विधेयकेभ्यो दिवसाः सुनिश्चिताः स्युः, एवमेव शनिवासरे रविवासरे चापि सदनसत्रं प्रचालयिष्यते। सर्वदलीयनेतारः सहयोगार्थं अभ्यर्थिताः सन्ति। मैं स्पष्ट रूप से ये कहना चाहता हूँ, तृणमूल कांग्रेस के राज्यसभा के नेता डेरेक ओब्रायन के अलावा सब पार्टी के नेता, जब हमने बात की, उन्होंने क्वेश्चन आवर डिस्पेंसेशन करने का, सस्पेंड करने के लिए उन्होंने एग्री हुआ है। और कई नेता, वरिष्ठ नेता ये हद तक भी कहा है ये विशिष्ट परिस्थिति है, कितने जल्दी जरूरी कामकाज निकल के आप ये खत्म कर सकते हो वो खत्म करो। ये भी सुझाव हमको अपोजिशन से मिला है। प्राशासनिक अधिकारिणां कार्यशैल्यां भद्रतर गुणवत्तायाः कृते केन्द्रीय मन्त्रिपरिषदा बुधवासरे कर्मयोगी योजनायाः कृते सहमति प्रदत्ता। एतदन्तर्गतं नियुक्तेरनन्तरं प्राशासनिकाधिकारिणः समेत्य अन्येषां प्राशासनिककार्मिकाणां क्षमतासंवर्धनार्थं विशेष प्रशिक्षणं प्रदास्यते। केन्द्रीय सूचना प्रसारण मन्त्रिणा प्रकाश जावडेकरेण निगदितं यत् कर्मयोगी इत्यनया योजनया प्राशासनिकाधिकारिभ्यः कार्मिकेभ्यश्च स्वीयां कार्यशैल्यां भद्रतर प्रदर्शनार्थं विशेष अवसरः प्रदास्यते। जावडेकरेण प्रोक्तं यत् कर्मयोगी योजनायाः अन्तर्गतं नागरिक सेवा क्षमता निर्माण योजनाभ्यः प्रधानमन्त्रिणः अध्यक्षत्वस्य एक परिषदः कृते प्रस्तावो पारितः। मुख्यमन्त्रिणो अस्य परिषदः सदस्याः भविष्यन्ति। भर्ती होने के बाद विभिन्न कर्मचारी अधिकारी उनकी लगातार क्षमतावर्धन कैसे हो, कार्यक्षमता कैसे बढ़े, इसके बारे में, और वो प्रभावी कैसे, कारगर कैसे साबित हो, इसके लिए क्षमतावर्धन का एक लगातार कार्यक्रम चलेगा और उसका नाम कर्मयोगी योजना है। तो ये एक बेहद ही महत्वपूर्ण सुधार है और 21वें सदी का सरकार के मानव संसाधन का सुधार का एक बहुत बड़ा ये सुधार कहला जाएगा और लोगों की अपेक्षाओं पर खरे उतरने वाले अधिकारी तैयार करना इसका मूल मकसद है। Incarnate a government servant into an ideal Karmayogi to serve the nation by enabling him to be creative, to be constructive, to be proactive and technically empowered. And the endeavor is also to end the culture of working in silos, as was being mentioned, and to overcome the multiplicity of training curriculum which we have because of the institutions spread all over the country, with the introduction of a common platform for uniform realization of nation's vision, uniform realization of our shared aspirations, of our shared future goals. And this way, it will provide a mechanism for continuous capacity building, a constant updating of the talent pool, and also provide an equal opportunity of professional as well as personal growth and esteem of self-training for value addition at all levels. प्रधानमन्त्रिणा श्रीमोदिना कर्मयोगी इत्यस्याः योजनायाः निर्णयं महत्वपूर्णं प्रतिपादयन् ट्वीट माध्यमेन लिखितं यत् मोदिना कर्मयोगी इत्यस्याः योजनायाः निर्णयं महत्वपूर्णं प्रतिपादितं। स्वीय ट्वीटालेखे तेन व्यलेखि यत् अद्य केन्द्रीय मन्त्रिपरिषदा नागरिक सेवा क्षमता विकासाय यो राष्ट्रियकार्यक्रमः पारितः, तेन प्रशासने मानव संसाधन प्रबन्धने महत्वपूर्णानि परिवर्तनानि भविष्यन्ति। अयं हि प्राशासनिककर्मिणां क्षमतासंवर्धनाय अत्याधुनिकसंरचनोपयोगं करिष्यति इति।
पुनरुत्पाटन प्रक्रियायाः चतुर्थे चरणे अस्य मासस्य 7 दिनाङ्कात् मेट्रो रेल सेवा समारप्स्यते। अद्य केन्द्रीय नागरिक विकास मन्त्रिणा हरदीप सिंह पुरी वर्येण मेट्रो रेल सेवाः समारब्धुं स्तरीय सञ्चालन प्रायोजना तावत् प्रख्यापिता। अवधेयास्पदं वर्तते यत् गत 5 मासेभ्यो देशे रेल मेट्रो सेवा सन्ति पिहिताः। इयं सेवा चरणबद्धरीत्या प्रारब्धा भविष्यति। एवं च महाराष्ट्र प्रशासनेन स्पष्टीकृतं यत् सितम्बर मासे तत्र मेट्रो रेल सेवायाः सञ्चालनं नैव भविष्यति। मेट्रो स्थानकेषु सुरक्षादृशाः सर्वोपायाः सन्ति सुनिश्चिताः। अपि च प्रवेशद्वारे सर्वत्र प्रक्षालनद्रव्यं स्थाप्यते। एवं च सर्वेषां कृते मुखावरणम् अनिवार्यं भविष्यति। भारत चीन देशयोर्मध्ये तृतीय स्तरीय संवाद कार्यक्रमः समनुष्ठितः। 3 दिवसेषु इयं तृतीया वार्ता वर्तते। चीनस्य अनुरोधे इयं वार्ता अनुष्ठिता। अवधेयास्पदं वर्तते यत् लद्दाखे चीनस्य अवैध प्रवेश प्रयासः भारतेन विफलीकृतः। तदनन्तरं वास्तविक नियन्त्रणरेखायां पुनः उभयोः देशयोः मध्ये उद्विग्नता विवर्धिता। अत्र हि विदेशमन्त्रालयेनोक्तं यत् चीनेन पूर्वसहमतिः उल्लङ्घिता। चीनपक्षतः एव दुष्प्रयासः एषः विहितः। मन्त्रालयेनोदीरितं यत् चीनेन स्थितिपरिवर्तनप्रयासः विहितः। चीनस्य प्रयासं विफलीकुर्वद्भिः भारतीयसैन्यबलेन उचितं प्रत्युत्तरितम्। संसदः वर्षाकालिकसत्रस्य तिथयः सुनिश्चिताः सञ्जाताः। सत्रं सितम्बर मासे 14 दिनाङ्कात् प्रारभ्य अक्टोबर 1 तारिकापर्यन्तं प्रचलिष्यति। कोरोना विषाणुतः सुरक्षायै नैके प्रबन्धाः कृताः सन्ति। 14 दिनाङ्के लोकसभायाः सत्रं 9 वादनतः 1 वादनपर्यन्तम्, एवं च राज्यसभायाः सत्रं मध्याह्ने 3 वादनतः सायं 7 वादनपर्यन्तं प्रचलिष्यति। अन्येषु दिवसेषु राज्यसभासत्रं 9 वादनतः 1 वादनपर्यन्तम्, एवं च लोकसभासत्रं मध्याह्ने 3 वादनतः सायं 7 वादनपर्यन्तं भविष्यति। संसदे अस्मिन् सत्रे न कोऽपि साप्ताहिकावकाशो भविष्यति। कोरोना विषाणुतः सुरक्षायै सर्वे सांसदमहोदयाः कोविड परीक्षणार्थं निवेदिताः सन्ति। अमेरिकीय मुक्तस्पर्धा मालिकायाः द्वितीयचक्रे अद्य भारतस्य सुमित नागलः विश्वस्य तृतीयमानाङ्कधारकं डोमिनिक थीम इत्येनं सम्मुखीकरिष्यति। अपरतः पुरुषवर्गे प्रथमाङ्कधारकः सर्बियादेशीयः नोवाक जोकोविच इत्यसौ तृतीयचक्रं प्राविशत्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।